प्यारे भक्तों, शनिवार का दिन भगवान शनि देव को समर्पित है। शनि देव न्याय के देवता हैं। शनि देव की पूजा आराधना करने से शनि देव अति प्रसन्न होते हैं और भक्तों को मनचाही मुराद भी पूरी करते हैं। शनि देव महाराज की पूजा करने से कोर्ट में चल रहे केस भी समाप्त हो जाते हैं। शनि देव न्यायप्रिय देवता हैं। कोई भी भक्त अगर सच्चे दिल से शनि देव महाराज को याद करता है, उनके मंत्रों का जाप करता है, तो शनि देव महाराज जल्द ही प्रसन्न होकर भक्तों को इच्छा पूरी करते हैं। तो आइए आज शनिवार के दिन शनि देव जी के मंत्रों का जाप करके शनि देव जी महाराज को प्रसन्न करके अपनी मनचाही इच्छा को पूरी करते हैं। तो चलिए मंत्र की शुरुआत करते हैं, लेकिन उससे पहले आपको बता दें कि आप अगर आपके पास टाइम नहीं है, टाइम की कमी है, तो आप इसे अपने मोबाइल में अवश्य सुनें। आपको वही लाभ मिलेगा जो मंत्र को जाप करने से मिलता है। तो चलिए मंत्र की शुरुआत करते। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलांजन समाभासं रविपुत्रं यमाग्रजं छाया मार्तंड संभूतं त्वं नमामि शनैश्चरम्। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं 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 त्वं नमामि शनैश्चरम्। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं। त्वं नमामि शनैश्चरम्। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं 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 त्वं नमामि शनैश्चरम्। नीलाञ्जन समाभासं रविपुत्रं यमाग्रजं। छायामार्तण्डसम्भूतं त्वं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं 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 छायामार्तण्डसम्भूतं त्वं नमामि शनैश्चरम्। नीलाञ्जन समाभासं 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 रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं। त्वं नमामि शनैश्चरम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं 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 त्वं नमामि शनैश्चरम्।